अयि राष्ट्रसेवापरायणाः श्रोतारः, आकाशवाण्याः संस्कृत साप्ताहिकीति श्रव्य संस्कृत पत्रिकायाः नूतनेऽस्मिन् अङ्के भवतां समेषां हार्दिकं स्वागतम्, अभिनन्दनं च। अहमस्मि दिव्यानन्द झाः। सर्वप्रथमं भवद्भ्यः सर्वेभ्यः 75तमं भारतीय स्वतन्त्रता दिवसम् उपलक्ष्य हार्दिक्यः शुभकामनाः। महतः हर्षस्य विषयः यत् अखिलेऽपि देशे अस्मिन् अवसरे सोत्साहम् अमृत महोत्सवस्य परिपालनं भवति। आगच्छन्तु अत्र वयमपि सहर्षं सम्मिलिताः भवामः। प्रियाः श्रोतारः, पावनेऽस्मिन् अवसरे मधुरेण आरम्भं कुर्मः। शृण्मस्तावत् सुभाषितमेकम्, तच्च सुमधुरेण स्वरेण प्रस्तौति मम सहयोगिनी लता आर्या वसिष्ठः। आत्मज्ञानी समारम्भः तत्क्षण धर्म नित्यता, यमर्थान्नापकर्षन्ति स वै पंडित उच्यते। जो अपनी योग्यता से भली भांति परिचित हो और उसी के अनुसार कल्याणकारी कार्य हैं, उसमें दुख सहने की शक्ति हो, जो विपरीत परिस्थिति में भी धर्म पथ से विमुख नहीं होता, वह व्यक्ति ज्ञानी कहलाता है। अहो साधु उक्तम्। मित्राणि, अग्रे सरामः सम्प्रति प्रसंग प्रभागं प्रति, यत्र लयतालपूर्वकं भारतमातुः वन्दनां करोति अस्माकं सहयोगी नरेन्द्र दत्त सेमवालः। गायन्ति देवाः किल गीतकानि, धन्यास्तु ते भारत भूमि भागे। स्वर्गापवर्गास्पदमार्गभूते, भवन्ति भूयः पुरुषाः सुरत्वात्। रत्नाकरधौतपदां हिमालयकिरीटिनीं, ब्रह्मराजर्षिरत्नाढ्यां वन्दे भारतमातरम्, वन्दे भारतमातरम्। सत्यमेव, अत एव उच्यते दुर्लभं भारते जन्म। अयि जागरूकाः श्रोतारः, सम्प्रति साप्ताहिकी वार्ता प्रभागे प्रस्तूयते साप्ताहिकः वैश्विकः वृत्तान्तः। अद्य अशेष जगतः साप्ताहिकीः वार्ताः आदाय उपस्थिता अस्ति अस्मदीया सहयोगिनी सुषमा कुमारी। प्रधानमन्त्रिणोक्तं यत् भारतदेशस्य आर्थिक वृद्धिमितिः पुनः वर्धते। तेन प्रोक्तं यत् गृहीयोद्योगाः समाह्वानानि सम्मुखीकर्तुं सर्वदा तत्पराः भवेयुः। अस्माकं भारतदेशे अन्ताराष्ट्रिय युव दिवसः सोल्लासम् आमानितः। युवकार्ये क्रीडामन्त्रिणा अनुराग ठाकुरेण नवदिल्ल्यां राष्ट्रिय युव पुरस्काराः अपि वितरिताः। प्रधानमन्त्री नरेन्द्र मोदी आत्मनिर्भर नारी शक्ति संवाद कार्यक्रमे भागं गृहीतवान्। दृश्य संवाद तन्त्रेण कार्यक्रमेऽस्मिन् श्रीमोदिना अध्यक्षता निर्व्यूढा। श्रीमोदी दीनदयाल अन्त्योदय स्वसहायता समूहस्य सामुदायिक संसाधन संस्थायाः सदस्यैः च सह सम्भाषितवान्। महाराष्ट्र प्रशासनेन गत रविवासरतः रात्रौ 10 यावत् भोजनावासयालयानां पुनः उद्घाटनाय अनुमतिः प्रदत्ता। अत्र प्रवेशार्थं जनानां कृते मुखावरकम् अनिवार्यं भविष्यति। इतः प्राक् कोविड प्रतिबन्धान् अभिलक्ष्य एते भोजनावासालयाः पिहिताः आसन्। भारतदेशे साम्प्रतं यावत् 52 कोटितोऽधिकाः जनाः कोविड रोधि सूच्यौषधं प्राप्तवन्तः। बांग्लादेशीय शासनेन कोविड महामारी कारणात् सर्वाणि शैक्षणिक संस्थानानि पिधातुम् आदिष्टाः। इतः प्राक् एतानि शैक्षणिक संस्थानानि जुलाई मासं यावत् पिहितानि आसन्। तत्र एकस्मिन्नेव दिवसे संक्रमणस्य सर्वाधिक प्रकरणानि पञ्जीकृतानि। हरियाणा प्रशासनेन टोक्यो ओलिम्पिक क्रीडा स्पर्धासु मल्लयुद्धे रजत पदक विजेतृणे रवि दहिया इत्यस्मै क्रीडकाय 4 कोटि रूप्यकाणि पुरस्कारत्वेन दातुं घोषितानि। राष्ट्रपतिना रामनाथ कोविन्देन हिमाचल प्रदेशे किन्नौरे भूस्खलन घटनायां मृतकान् जनान् प्रति गम्भीरः शोकः प्रकटितः। श्रुताः अस्माभिः साप्ताहिक्यः वार्ताः। मान्याः श्रोतारः, अद्य ज्ञानविज्ञानाख्ये साक्षात्कार प्रभागे अस्माभिः साकं संवादाय उपस्थिताः विद्यन्ते साहित्यशास्त्रमर्मज्ञाः सुकवयः आचार्याः प्रोफेसर रमाकान्त पाण्डेय महाभागाः।
सम्प्रति अस्मदीय सहयोगिना सुनील जोशिना साधितेन संवाद माध्यमेन जानीमः भारतीय ज्ञान प्रवाहं प्रति पाण्डेयवराणां विचारान्। सुख्याताः वैयाकरणाः काव्यशास्त्र विशारदाः सुकवयश्च प्रोफेसर रमाकान्त पाण्डेयवर्याः अद्य आकाशवाण्यां सन्ति अस्माकं विशिष्टातिथयः। आचार्याः स्वतन्त्रतायाः 75वर्षपूर्तिम् उपलक्ष्य अद्य अत्र विशेष संवादे अहं सुनीलः जोशी भवतां हार्दं स्वागतं करोमि। धन्यवादाः। स्वतन्त्रतायाः अमृत महोत्सव कार्यक्रमे आगत्य अहम् अतीव हर्षम् अनुभवामि। आचार्याः, यदा वयं प्राचीन संस्कृत साहित्यस्य चर्चां कुर्मः तदा तत्र राष्ट्रिय भावनायाः कीदृशं स्वरूपं तत्र लभ्यते? अस्माकं मन्त्रद्रष्टारः ऋषयः पृथिवीं सदैव पूजयन्ति। स्योना, अन्रिक्षरा, निवेशिनी, ऊर्जस्वती, पयस्वती इत्यादीनि विशेषणपदानि तत्र पृथिव्याः कृते प्रयुक्तानि सन्ति। पृथिवी तत्र मातुः रूपेण स्थापिता वर्तते। माता भूमिः पुत्रोऽहं पृथिव्याः इति यद्वैदिकं वचनं वर्तते तत् सर्वत्र प्रसिद्धम् अस्ति। अस्माकं मार्कण्डेय पुराणे भारतं नाम यद्वर्षं दक्षिणेन मयोदितं तत्कर्म भूमिर्नान्यत्र सम्प्राप्तिः पुण्यपापयोः एतत् प्रधानं विज्ञेयम् यत्र सर्वं प्रतिष्ठितम् इत्यादि रूपेण भारतवर्षस्यापि महत्त्वं वर्णितम् अस्ति। गरुड़ पुराणस्य उत्तरखण्डे तु गायन्ति देवाः किल गीतकानि धन्यासुते भारत भूमिभागे स्वर्गापवर्गस्य फलार्जनाय भवन्ति भूयः पुरुषाः सुरत्वात् इत्यादि रूपेण भारत भूमेः महत्त्वं वर्णितम् अस्ति। वस्तुतः अस्माकं वैदिक साहित्ये पृथिव्याः यद्वर्णनम् अस्ति अथवा राष्ट्रस्य यद्वर्णनम् अस्ति, राष्ट्रस्य यत् महत्त्वं वर्णितं वर्तते तदुपजीव्य पुराणेषु अथ च परवर्ति महाकाव्येषु महाभारते रामायणादिषु च समग्रस्य राष्ट्रस्य महत्त्वं वर्णितं वर्तते। आचार्याः, स्वातन्त्र्य संग्रामे संस्कृत पत्रकारितायाः भूमिकां कथं पश्यन्ति भवन्तः? स्वातन्त्र्य संग्रामे संस्कृत पत्रकारितायाः महती भूमिका समभवत्। शताधिक संस्कृत पत्रिकाः तस्मिन् काले प्रकाश्यन्ते स्म। तासु अप्पा शास्त्री राशिवडेकर महोदयस्य संस्कृत चन्द्रिका एका आसीत्, अथ च अपरा सुनृतवादिनी इति पत्रिका आसीत्। तत्र आङ्ग्लशासकानां विरुद्धम् अप्पा शास्त्री राशिवडेकर महोदयानां सम्पादकीयम् अग्निवृष्टिं करोति स्म। तेषां सम्पादकीयं श्रुत्वा ये युवानः क्रान्तिवीराः सन् ते अहमहमिकया स्वातन्त्र्य संग्रामे भागं गृह्णन्ति स्म। भवन्तः जानन्ति केसरी इति समाचारपत्रस्य सम्पादकाः अस्माकं लोकमान्य बालगंगाधर तिलक महोदयाः आसन्। ते यदा आङ्ग्लशासकैः कारागारे निरुद्धाः तदा अतीव निर्भीकतया अस्माकम् अप्पा शास्त्री राशिवडेकर महोदयाः एकं काव्यं लिखितवन्तः। निगदन्तु निसर्ग दुर्धियो निगडं दूषणमित्यमुं तव अपरं स तथापि भूषणं भवतो येन विशिष्य पूज्यते। अर्थात यत् अस्माकं निगडं वर्तते अर्थात हथकड़ी पदेन यदुच्यते तद् भवतु नाम दूषणं, किन्तु अद्य बालगंगाधर तिलक महोदयस्य हस्ते पतित्वा तदपि भूषणं जातम् इत्येवं रूपेण ते एकं काव्यं लिखितवन्तः। तच्च काव्यं संस्कृत चन्द्रिकायां प्रकाशितम् अभवत्। एतादृश नैकानि काव्यानि अथ च तेषां सम्पादकीयानि यानि आसन् तानि प्रत्यहं प्रकाश्यन्ते स्म। तत् पठित्वा तत् श्रुत्वा च अस्माकं स्वातन्त्र्यवीरैः गतिः प्राप्यते स्म। आचार्याः, अस्माकं श्रोतारः इदम् अपि ज्ञातुकामाः सन्ति यत् ते के संस्कृतज्ञाः आसन् स्वातन्त्र्य समरसैनिकाः यैः राष्ट्रैक्यस्य उदात्त भावना सम्पूर्णे राष्ट्रे प्रसारिता। अतीव समीचीनः प्रश्नः। तदानीं न केवलं संस्कृत विद्वांसः अपि तु संस्कृतस्य छात्राः अपि स्वातन्त्र्य संग्रामे भागं गृह्णन्ति स्म। ते प्राणपणेन स्वतन्त्रता संग्रामे कार्यं कुर्वन्ति स्म। भारत मातुः सेवा अथ च संस्कृत भाषायाः संरक्षणम् इति उभयमपि तेषां
संस्कृत विदुषाम् अथ च संस्कृत छात्राणां लक्ष्यम् अभवत्। भवन्तः जानन्ति लोकमान्य बालगंगाधर तिलक महोदयः अतीव प्रसिद्धाः संस्कृत विद्वांसः आसन्। वीर सावरकरः सोऽपि महान् संस्कृतोपासकः आसीत्। प्रेमचंद्र तर्क पंचाननः यः बंगदेशीयः सोऽपि संस्कृत विद्वान् आसीत्। शिवकुमार शास्त्रिणः ये महान्तः पंडिताः आसन्, काश्यां ये निवसन्ति स्म, तेऽपि महान्तः संस्कृत विद्वांसः आसन्। एते सर्वे स्वतन्त्रता संग्रामे भागं गृहीतवन्तः। एवमेव संस्कृत छात्राणां यदि भूमिकां स्वातंत्र्य संग्रामे पश्यामः तर्हि चन्द्रशेखर आजादस्य नाम सर्वप्रथमम् आयात्। तदानीं चन्द्रशेखर आजादः काशिक राजकीय संस्कृत महाविद्यालये मध्यमा कक्षायाम् अधीयानः आसीत्। स च स्वल्पवयस्कः संस्कृत छात्रः आसीत्। तेन असहयोगी संस्कृत छात्र समितिः काचित् निर्मिता, अथ च प्राणपणेन राष्ट्रैक्य भावनायाः विश्वस्मिन्नपि विश्वे तेन प्रसारः कृतः। एवं संस्कृत छात्राणां संस्कृत विदुषां च सुमहद् योगदानं वर्तते स्वातन्त्र्य संग्रामे। आचार्याः ऐषमस्तन्याः स्वतन्त्रतायाः अमृत महोत्सवस्य अवसरे राष्ट्रिय भावनायाः अद्भुतं निदर्शनं संस्कृत साहित्य माध्यमेन भवद्भिः अस्माकं श्रोतृजनानां कृते अवबोधितम्। अस्य संवादस्य कृते च भवद्भिः समयः परिकल्पितः, अतः अहं भवद्भ्यः धन्यवादान् प्रकाशयामि। नमो नमः। धन्यवादाः भवतां कृतेऽपि। प्रोफेसर रमाकान्त पाण्डेय महाभागानां प्रेरकानि वचनानि श्रुत्वा जाताः वयम् अतितराम् आप्लाविताः। चलो मिलकर एक शुरुआत करें, चलो एक फैसला आज करें, मास्क नहीं तो टोकेंगे, कोरोना को रोकेंगे, चलो एक इरादा करते हैं, चलो कुछ वादा करते हैं, मास्क नहीं तो टोकेंगे, कोरोना को रोकेंगे। अयि संस्कृत समाराधकाः आगच्छन्तु संस्कृत दिग्दर्शनी प्रभागे, यत्र विश्वस्मिन् अपि विश्वे संस्कृत संवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति पुरुषोत्तम शर्मा। उत्तर प्रदेशस्य वाराणसी स्थितेन आर्यावर्त सिद्धान्त संरक्षक न्यासेन अथ च वेदशास्त्रानुसन्धान केन्द्रेण सोमवासरात् बुधवासरं यावत् त्रिदिवसीया विद्वत् समागम संगोष्ठी समायोजिता। अस्यां संगोष्ठ्यां सम्पूर्णदेशात् प्रतिष्ठितैः विद्वद्भिः शास्त्र संरक्षणोपायाः सम्प्रस्तुताः। भारतीय ज्ञान परम्परां समुन्नेतुं च संकल्पः स्वीकृतः। झारखण्डस्य दुमका जनपदस्थे संताल परगना महाविद्यालयस्य स्नातकोत्तर संस्कृत विभागस्य अथ च नागपुर स्थितस्य भारतीय शिक्षण मण्डलस्य संयुक्त तत्त्वावधाने वर्तमान परिदृश्ये श्रीमद्भगवद्गीतायाः औचित्यं प्रासंगिकता च इति विषये एका संगोष्ठी समायोजिता। दृश्यांकन माध्यमेन आयोजितायां संगोष्ठ्यां विद्वद्भिः श्रीमद्भगवद्गीतायाः सार्वकालिकोपादेयता प्रतिपादिता। उत्तराखण्डस्य कर्णप्रयागस्थेन डॉ शिवानंद नौटियाल राजकीय स्नातकोत्तर महाविद्यालयस्य संस्कृत विभागेन भौम बुधवासरयोः द्विदिवसीया राष्ट्रिया संगोष्ठी समायोजिता। आधुनिक परिप्रेक्ष्ये संस्कृत वाङ्मयस्य प्रासंगिकता विषयमधिकृत्य आयोजितायाम् अस्यां संगोष्ठ्याम् आदेशात् विद्वद्भिः सहभागिता कृता। एवमेव सर्वत्र अविरलं प्रवहतु संस्कृतधारा सन्ततम् इति वयं कामयामहे। अयि रसिकाः श्रोतारः, अद्य बालमनोवल्लरी प्रभागे मम सहयोगिनी साधना शर्मा प्रस्तौति रुचिकरां ज्ञानप्रदां च एकां बालकथाम्। बालाः किं जानन्ति भवन्तः यत् स्वर्गे के निवसन्ति? सत्यं, देवाः। किं जानन्ति भवन्तः यत् ते स्वर्गे कथं निवसन्ति? एतस्मिन् सन्दर्भे इदानीम् अहं कथां श्रावयामि। कथायाः शीर्षकः अस्ति बुद्धिः सर्वार्थ साधिका। स्वर्गे स्वं स्वम् अधिकारं कर्तुं देवानां दानवानां च मध्ये संघर्षः प्रवृत्तः।
भगवान् विष्णुः वारं वारं पृथक् पृथक् तान् तेषां हितम् अहितं च प्रबोधितवान्, परन्तु अनुकूलः परिणामः न आगतः। अतः भगवान् विष्णुः एकां प्रतिस्पर्धाम् आयोजितवान्। देवान् दानवान् च भोजनाय निमन्त्रितवान्। कथितवान् च यत् ये अत्र विजेष्यन्ते ते एव स्वर्गे अधिकारं करिष्यन्ति, किन्तु भोजनं कर्तुं कश्चित् अपि कूर्परं तिरस्कीनं न कुर्यात्। इदं तु असम्भवम्। हस्तेन मुखं भोजनं प्रापयितुं कूर्परस्य तिरस्किनीकरणम् आवश्यकमेव। इदानीं दानवाः पशुवत् भोजनम् अकुर्वन्। तत्रैव देवाः परस्परं सम्मुखे उपविश्य स्वहस्तेन अन्यं भोजयन्तः, अन्येन हस्तेन च स्वयं भोजनं कृतवन्तः। भगवान् विष्णुः देवानां बुद्धिकौशलं दृष्ट्वा देवान् एव प्रतियोगितायां विजितान् अघोषयत्। ततः देवाः स्वर्गे अधिकारिणः सन्ति। अत एव उच्यते येषां पार्श्वे मतिः स्वीया ते न मुह्यन्ति संकटे। अहो रुचिकरा ज्ञानप्रदा च बालकथा। मान्याः श्रोतारः, अग्रिमः प्रभागोऽस्ति एकं भारतं श्रेष्ठं भारतम् इति, यत्र मम सहयोगिनी मुदिता वेतालः प्रस्तौति राष्ट्रियैक्यद्योतकं संस्कृत हिन्दी राजस्थानी भाषा संगमम्। प्रथमं वाक्यमस्ति अस्माकं देशः अस्मिन् वर्षे स्वतन्त्रतायाः 75तमं वार्षिक आयोजनम् आमानयति। पहला वाक्य है हमारा देश इस वर्ष आजादी की 75वीं वर्षगांठ मना रहा है। राजस्थानी में आपरो देश इन साल आजादी री 75वीं वर्षगांठ मना रियो है। द्वितीयं वाक्यमस्ति अस्मिन् वर्षे स्वतन्त्रतायाः अमृत महोत्सव कार्यक्रमः आयोज्यते। दूसरा वाक्य है इस वर्ष आजादी का अमृत महोत्सव कार्यक्रम आयोजित किया जा रहा है। राजस्थानी में इन साल आजादी रो अमृत महोत्सव मनायो जावे। तृतीयं वाक्यमस्ति अस्य अंतर्गतं संपूर्ण देशे अनेक आयोजनानि भविष्यन्ति। तीसरा वाक्य है इसके अंतर्गत पूरे देश में अनेक आयोजन होंगे। राजस्थानी में इंड्रे मोय सगड़ा देश में घणा कार्यक्रम आयोजित हेवेला। चतुर्थं वाक्यमस्ति अमृत महोत्सवस्य उद्घाटनं मार्च मासस्य 12 दिनांके अभवत्। चौथा वाक्य है अमृत महोत्सव का उद्घाटन 12 मार्च को किया गया। राजस्थानी में अमृत महोत्सव रो उद्घाटन 12 मार्च ने कीनो किए। पंचमं वाक्यमस्ति एतत् आयोजनं वर्षद्वयं यावत् प्रवर्तयिष्यते। पांचवा वाक्य है यह आयोजन 15 अगस्त 2023 तक चलेगा। राजस्थानी में ओ आयोजन 15 अगस्त 2023 तोई चालेला। धन्यवादाः। संस्कृत भाषाया सह राजस्थानी भाषायाः अयं संयोगः स्यात् नूनम् आह्लादकरः ज्ञानवर्धकश्च। मित्राणि, इदानीम् अन्वीक्षिकी इत्याख्ये प्रभागे इतिहासगतानां कतिपयानां घटनानां स्मरणं क्रियते। अगस्त मासस्य 10 दिनाङ्के आसीत् भारतीय शास्त्रीय संगीत मर्मज्ञस्य पण्डित विष्णु नारायण भातखण्डे वर्यस्य जन्मदिवसः। अस्मिन्नेव दिवसे आमानितः भारतस्य पूर्व राष्ट्रपतेः वराह वेङ्कटगिरेः अपि जन्मदिवसः। अगस्त मासस्य 12 दिनाङ्के आसीत् भारतीय वैज्ञानिक श्रेष्ठस्य विक्रम अम्बालाल साराभाई वर्यस्य जन्मदिवसः। सहृदयाः श्रोतारः, भवद्भिः सह संवाद प्रवर्तनस्य प्रत्यावर्तनवेला सम्प्रति समापन्नास्ति। इमं कार्यक्रमम् उपसंहर्तुम् अनुज्ञायताम् एष दिव्यानन्दः। संस्कृत साप्ताहिकीति कार्यक्रम विषये भवन्तः स्वकीयान् उद्गारान् प्रकाशयितुम् अर्हन्ति। एतदर्थम् अस्माकम् ईमेल सङ्केतः अस्ति संस्कृत साप्ताहिकी SANSKRITSAAPTAAHIKEE@gmail.com। अग्रिमे सप्ताहे अस्मिन्नेव काले अभिनवम् एकम् अङ्कम् आदाय पुनः उपस्थास्यामहे। भवेत् तावत् मङ्गलम्। जयतु संस्कृतम्, जयतु भारतम्।